प्रियमित्राणि नमस्कारः। अष्टमकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयपाठस्य चतुर्थं भागं पठामः। पाठस्य नाम अस्ति भगवदज्जुकम् इति। मित्राणि, पाठस्य प्रथमे भागे अस्माभिः पठितं यत् यमपुरुषः गणिकायाः प्राणं परिव्राजकस्य शरीरे संस्थापयति। एवञ्च परिव्राजकस्य आत्मा गणिकायाः शरीरे वर्तते। अर्थात् पुरुषस्य आत्मा महिलायाः शरीरे तथा महिलायाः आत्मा पुरुषस्य शरीरे अस्ति। अग्रे किम् अभवत् इति अस्मिन् भागे पठामः। आदौ एतत् नाट्यांशं पश्यामः। वैद्यः: गुलिकाः मया आनीताः, उदकम् उदकम्। चेटी: इदम् उदकम्। वैद्यः: गुलिकाः अवघट्टयामि। आदौ शब्दार्थान् पश्यामः। गुलिकाः इत्यत्र गुलिका इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। अर्थात् औषधगुलिकाः। मया इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अर्थात् वैद्येन। आनीताः इति अस्मिन् पदे आङ् उपसर्गः नी इति धातुः इति प्रत्ययः आकारान्त स्त्रीलिङ्गशब्दः कृता विभक्तिः एकवचनम् अस्ति। स्वीकृत्य आगतवान् इति भावः। उदकम् इत्यत्र उदक इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। जलम् इत्यर्थः। इदम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनं वर्तते। एतत् इत्यर्थः। अवघट्टयामि इति अस्मिन् क्रियापदे अव उपसर्गः घट् इति धातुः लट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। पेषणं करोमि इति पीसता हूँ इति हिन्द्यर्थः। अधुना भावार्थम् अवगच्छामः। आनीताः। काः आनीताः? गुलिकाः आनीताः। गुलिकाः केन आनीताः? गुलिकाः मया अर्थात् वैद्येन आनीताः। वैद्यः किं वाञ्छति? वैद्यः उदकं वाञ्छति। का वैद्याय उदकं ददाति? चेटी वैद्याय उदकं ददाति। अवघट्टयामि अर्थात् अवघट्टनं करोमि। कः अवघट्टनं करोति? वैद्यः अवघट्टनं करोति। वैद्यः काः अवघट्टयति? वैद्यः गुलिकाः अवघट्टयति। अग्रिमं संवादं पठामः। गणिका सन्न्यासिनः स्वरेण: मूर्खवैद्य, जानासि कतमेन सर्पेण इयं दष्टा? इदानीं शब्दार्थान् पश्यामः। सन्न्यासिनः इत्यत्र सन्न्यासिन् इति नकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। अर्थात् परिव्राजकस्य। स्वरेण इत्यत्र स्वर इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अर्थात् ध्वनिना इति अर्थः। मूर्ख इत्यत्र मूर्ख इति अकारान्तपुल्लिङ्गशब्दः संबोधने प्रथमा विभक्तिः एकवचनं वर्तते। अर्थात् हे मंदबुद्धे। वैद्य इत्यत्र
वैद्य इति अकारान्त पुल्लिङ्गशब्दः सम्बोधने प्रथमा विभक्तिः एकवचनम् अस्ति। चिकित्सक इत्यर्थः। जानासि इति अस्मिन् क्रियापदे ज्ञा इति धातुः लट् लकारः मध्यमपुरुषः एकवचनरूपं वर्तते। अवगच्छसि इत्यर्थः। जानते हो इति हिन्द्यर्थः। कतमेन इत्यत्र कतम इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। केन इत्यर्थः। सर्पेण इत्यत्र सर्प इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनं वर्तते, अर्थात् भुजङ्गेन इति अर्थः। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं वर्तते। एषा इत्यर्थः, अर्थात् वसन्तसेना इति। दष्टा इति अस्मिन् पदे दश् इति धातुः क्ता इति प्रत्ययः आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। दन्तैः कर्तिता इति भावार्थः। इदानीं वाक्यस्य भावम् अवगच्छामः। जानासि अर्थात् अवगच्छसि। कः जानाति? वैद्यः जानाति। कीदृशः वैद्यः जानाति? मूर्खः वैद्यः जानाति। दष्टा। का दष्टा? इयम् अर्थात् वसन्तसेना दष्टा। वसन्तसेना केन दष्टा? वसन्तसेना सर्पेण दष्टा। गणिका किं वदति? मूर्खवैद्य जानासि कतमेन सर्पेण इयं दष्टा इति गणिका वदति। गणिका केन वदति? गणिका स्वरेण वदति। गणिका कस्य स्वरेण वदति? गणिका सन्न्यासिनः स्वरेण वदति। अग्रिमं संवादं पठामः। वैद्यः: अरे इयं प्रेतेन आविष्टा। गणिका: शास्त्रं जानासि? वैद्यः: अथ किं? गणिका: ब्रूहि वैद्यशास्त्रम्। अधुना शब्दार्थान् पश्यामः। अरे इति आश्चर्यबोधकं पदम् अस्ति। अहो इत्यर्थः। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वसन्तसेना। प्रेतेन इत्यत्र प्रेत इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् प्रेतद्वारा। आविष्टा इति अस्मिन् पदे आङ् इति उपसर्गः विष् इति धातुः भूतकालिक क्ता प्रत्ययः आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। गृहीता इति। शास्त्रम् इत्यत्र शास्त्र इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् शास्त्रविद्याम्। ब्रूहि इति अस्मिन् क्रियापदे ब्रू इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनं वर्तते। वद इत्यर्थः। वैद्यशास्त्रम् इत्यत्र वैद्यशास्त्र इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् चिकित्साशास्त्रम्। अधुना प्रश्नोत्तराणां माध्यमेन भावं जानीमः। आविष्टा अर्थात् गृहीता। का आविष्टा? इयम् अर्थात् वसन्तसेना आविष्टा। इयं वसन्तसेना केन आविष्टा? इयं वसन्तसेना प्रेतेन आविष्टा। त्वं शास्त्रं जानासि?
इति वाक्यं कः कं प्रति वदति? त्वं शास्त्रं जानासि इति वाक्यं वसन्तसेना वैद्यं प्रति वदति। गणिका वैद्यं किं कर्तुं वदति? गणिका वैद्यं वैद्यशास्त्रं वक्तुं वदति। तदा वैद्यः किं कृतवान् इति अग्रे पश्यामः। वैद्यः शृणोतु भवती। वातिकाः पैतिकाश्चैव श्लैष्मिकाश्च महाविषाः त्रीणि सर्पा भवन्त्येते चतुर्थो नाधिगम्यते। आदौ अस्य पद्यस्य पदच्छेदं पश्यामः। वातिकाः पैतिकाः च एव श्लैष्मिकाः च महाविषाः त्रीणि सर्पाः भवन्ति एते चतुर्थः न अधिगम्यते। इदानीम् अन्वयं कुर्मः। वातिकाः पैतिकाः श्लैष्मिकाः च एते त्रीणि एव महाविषाः सर्पाः भवन्ति, चतुर्थः च न अधिगम्यते। इदानीं शब्दार्थान् पश्यामः। शृणोतु इति अस्मिन् क्रियापदे श्रु इति धातुः लोट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् श्रवणं करोतु इति। वातिकाः इत्यत्र वातिक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् वातरोगाः इत्यर्थः। पैत्तिकाः इत्यत्र पैत्तिक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् पित्तरोगाः इत्यर्थः। श्लैष्मिकाः इत्यत्र श्लैष्मिक् इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् कफरोगाः इति। महाविषाः इत्यत्र महाविष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् महान्तः विषरोगाः इति। न इति अव्ययम् अर्थात् नहि। अधिगम्यते इति अस्मिन् क्रियापदे अधि उपसर्गः कर्मणि गम् इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, ज्ञायते इत्यर्थः। अधुना श्लोकस्य भावार्थं जानीमः। भवन्ति अर्थात् वर्तन्ते। के भवन्ति? सर्पाः भवन्ति। कीदृशाः सर्पाः भवन्ति? महाविषाः सर्पाः भवन्ति। महाविषाः सर्पाः कति भवन्ति? महाविषाः सर्पाः त्रयः भवन्ति। त्रयः महाविषाः सर्पाः के सन्ति? वातिकाः पैत्तिकाः श्लैष्मिकाः च एते त्रयः महाविषाः सर्पाः सन्ति। कतमः सर्पः न अधिगम्यते? चतुर्थः सर्पः न अधिगम्यते इति। इदानीम् अस्य पद्यस्य भावार्थं पश्यन्तु। श्रूयतां भवति। एते त्रयः महान्तः विषधारिणः सर्पाः भवन्ति। प्रथमः वातसम्बन्धी महान् विषधारी सर्पः अस्ति। द्वितीयः पित्तसम्बन्धी महान् विषधारी सर्पः अस्ति। तृतीयः कफसम्बन्धी महान् विषधारी सर्पः अस्ति। एतान् विहाय चतुर्थः सर्पः न प्राप्यते इति। सः वैद्यः चिकित्साशास्त्रं भाषां च न जानाति, अतः सः व्यर्थम् एव किमपि वदति। एवञ्च त्रीणि सर्पाः इति अशुद्धम् उच्चारणम् अपि करोति। तत् श्रुत्वा गणिकायाः शरीरे स्थितः
परिव्राजकः वदति यत् गणिका अयमपशब्दः त्रयः सर्पा इति वक्तव्यं, त्रीणि नपुंसकं भवति। वैद्यः अरे अरे इयं वैयाकरणसर्पेण खादिता भवेत्। गणिका कियन्तो विषवेगाः? वैद्यः विषवेगाः 100। अधुना अस्य शब्दार्थान् पश्यामः। अपशब्दः इत्यत्र अपशब्द इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अशुद्धः शब्दः। त्रयः इत्यत्र संख्यावाचकः त्रि इति शब्दः पुल्लिङ्गं प्रथमा विभक्तिः नित्यबहुवचनम् अस्ति। सर्पा इति अत्र सन्धिकारणात् विसर्गस्य लोपः अभवत्। अत्र सर्प इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् भुजङ्गाः। वक्तव्यम् इति अस्मिन् पदे वच् इति धातुः, तव्यत् इति प्रत्ययः अस्ति, कथनीयम् इत्यर्थः। त्रीणि इत्यत्र संख्यावाचकः त्रि शब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः नित्यबहुवचनम् अस्ति। नपुंसकम् इत्यत्र नपुंसक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नपुंसकलिङ्गशब्दः। वैयाकरणसर्पेण इत्यत्र वैयाकरणसर्प इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। यः सर्पः व्याकरणं जानाति सः वैयाकरणसर्पः इत्यर्थः। खादिता इति अस्मिन् पदे खाद् इति धातुः भूतकालिक क्ता प्रत्ययः आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। भक्षिता इत्यर्थः। भवेत् इति अस्मिन् क्रियापदे भू इति धातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। स्यात् इत्यर्थः। कियन्तः इति पदे कियत् इति तकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् कति इत्यर्थः। विषवेगाः इत्यत्र विषवेग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् विषप्रभावाः इति। इदानीम् अस्य भावं जानीमः। भवति अर्थात् अस्ति। किं भवति? नपुंसकं भवति। किं नपुंसकं भवति? पदं नपुंसकं भवति। किं पदं नपुंसकं भवति? त्रीणि इति पदं नपुंसकं भवति। त्रीणि इति नपुंसकं, तर्हि किं वक्तव्यं? त्रयः इति वक्तव्यं। किमर्थं त्रीणि न त्रयः एव इति वक्तव्यं? सर्पाः इति पुल्लिङ्गशब्दः, अतः त्रयः इति पुल्लिङ्गपदं वक्तव्यं। त्रीणि तु नपुंसकं भवति। अयम् अपशब्दः, अत्र अयम् इति पदं कस्मै प्रयुक्तम्? अयम् अपशब्दः, अत्र अयम् इति पदं त्रीणि इति शब्दाय प्रयुक्तम्। त्रीणि इति कीदृशः शब्दः अस्ति? त्रीणि इति अपशब्दः अस्ति। अपशब्दः इति पदस्य कः अभिप्रायः अस्ति? अपशब्दः अर्थात् अशुद्धः शब्दः इति अभिप्रायः वर्तते। भवेत् अर्थात् स्यात्। का भवेत्? इयं भवेत्। वाक्ये इयम् इति पदं कस्यै प्रयुक्तं? वाक्ये इयम् इति पदं
वसन्तसेनायै प्रयुक्तम्। इयं वसन्तसेना कीदृशी भवेत्? इयं वसन्तसेना खादिता भवेत्। इयं वसन्तसेना केन खादिता भवेत्? इयं वसन्तसेना सर्पेण खादिता भवेत्। इयं वसन्तसेना कीदृशेन सर्पेण खादिता भवेत्? इयं वसन्तसेना वैयाकरणसर्पेण खादिता भवेत्। कियन्तः विषवेगाः सन्ति इति कः कं प्रति वदति? कियन्तः विषवेगाः सन्ति इति गणिकायाः शरीरे स्थितः परिव्राजकः वैद्यं प्रति वदति। कियन्तः विषवेगाः सन्ति? अस्य प्रश्नस्य वैद्यः किम् उत्तरं ददाति? 100 विषवेगाः सन्ति इति वैद्यः उत्तरं ददाति। किं वैद्यः उचितम् उत्तरं दत्तवान्? न, वैद्यः उचितम् उत्तरं न दत्तवान्। तत् अनुचितम् उत्तरं श्रुत्वा गणिकायाः शरीरे स्थितः परिव्राजकः क्रोधेन पुनः वदति, गणिका, न 7 विषवेगाः तद्यथा रोमाञ्चो मुखशोषश्च वैवर्ण्यं चैव वेपथुः हिक्काश्वासश्च सम्मोहः 7 विषविक्रियाः। आदौ अस्य श्लोकस्य पदच्छेदं कुर्मः। रोमाञ्चः, मुखशोषः च वैवर्ण्यं च एव वेपथुः हिक्का श्वासः च सम्मोहः 7 एताः विषविक्रियाः। इदानीम् अन्वयं कुर्मः। रोमाञ्चः, मुखशोषः च वैवर्ण्यं वेपथुः च हिक्का श्वासः सम्मोहः च एताः 7 एव विषविक्रियाः भवन्ति। अधुना शब्दार्थान् पश्यामः। तद्यथा इत्यत्र तद्यथा इति विभागः, अर्थात् उदाहरणार्थं। रोमाञ्चः इत्यत्र रोमाञ्च इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् रोमहर्षः इति अर्थः। मुखशोषः, अत्र मुखशोष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् मुखस्य शोषणम्। वैवर्ण्यं, वैवर्ण्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् मुखस्य कान्तेः ह्रासः। वेपथुः इत्यत्र वेपथु इति उकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, कम्पनम् इत्यर्थः। हिक्का इत्यत्र हिक्का इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, हिक्कारः इत्यर्थः। हिच्की इति हिन्द्यर्थः। श्वासः इत्यत्र श्वास इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, अर्थात् श्वासविकारः। सम्मोहः इत्यत्र सम्मोह इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, मूर्च्छा इत्यर्थः। एताः इत्यत्र एतत् इति तकारान्तसर्वनामशब्दः स्त्रीलिङ्गं, प्रथमा विभक्तिः बहुवचनम् अस्ति, इमाः इत्यर्थः, अथवा विक्रियाः। विषविक्रियाः, विषविक्रियाः इत्यत्र विषविक्रिया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् विषस्य प्रभावाः। अधुना भावम् अवगच्छामः। रोमहर्षः, मुखस्य शोषणं,
मुखस्य कान्तेः ह्रासः, शरीरस्य कम्पनं, हिक्कारः, श्वासविकारः, मूर्छा च एते 7 विषस्य प्रभावाः सन्ति इति गणिकायाः शरीरे स्थितः परिव्राजकः वदति। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। कति विषवेगाः सन्ति? 7 विषवेगाः सन्ति। 7 ते विषवेगाः इति कः कं प्रतिवदति? 7 ते विषवेगाः इति गणिकायाः शरीरे स्थितः परिव्राजकः वैद्यं प्रतिवदति। श्लोके विषविक्रियाः इति पदस्य कः अभिप्रायः अस्ति? विषविक्रियाः अर्थात् विषवेगाः अथवा विषप्रभावाः इति अभिप्रायः अस्ति। काः च ताः विषक्रियाः सन्ति? रोमाञ्चः, मुखशोषः, वैवर्ण्यं, वेपथुः, हिक्का, श्वासः, सम्मोहः च एताः विषक्रियाः सन्ति। अग्रिमं संवादं पठामः। वैद्यः वदति, न खल्वस्माकं विषयः, नमो भगवत्यै, गच्छामि तावदहम्। आदौ शब्दार्थान् पश्यन्तु। न इति निषेधार्थबोधकम् अव्ययपदं वर्तते, नहि इत्यर्थः। खलु इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति, निश्चयेन इत्यर्थः। अस्माकम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं, षष्ठी विभक्तिः, बहुवचनं वर्तते, अर्थात् वैद्यस्य। हमारा इति भावः। विषयः इत्यत्र विषय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः, एकवचनम् अस्ति, क्षमतायाः कार्यम् इति भावार्थः। नमः इति अव्ययपदं वर्तते, अर्थात् नमस्कारः इति अर्थः। भगवत्यै इत्यत्र भगवती इति ईकारान्तस्त्रीलिङ्गशब्दः चतुर्थी विभक्तिः, एकवचनम् अस्ति, अर्थात् देव्यै इति अर्थः। गच्छामि इति अस्मिन् क्रियापदे गम् इति धातुः, लट् लकारः, उत्तमपुरुषः, एकवचनं च वर्तते। गमनं करोमि अथवा यामि इति अर्थः। तावत् इति अव्ययपदं वर्तते। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् वैद्यः। इदानीम् अस्य वाक्यस्य भावार्थम् अवगच्छामः। न अस्ति। कः न अस्ति? विषयः न अस्ति। केषां विषयः न अस्ति? अस्माकं विषयः न अस्ति। कस्यै नमः? भगवत्यै नमः। गच्छामि अर्थात् गमनं करोमि। कः गमनं करोति? अहम् अर्थात् वैद्यः गमनं करोति। अत्र यमपुरुषः सर्वं पश्यन् आसीत्। सः उक्तवान् यत् यमपुरुषः भगवन् मुच्यतां गणिकायाः शरीरं। गणिका अस्तु। यमपुरुषः यथा अस्याः जीवविनिमयं कृत्वा यावदहमपि स्वकार्यमनुतिष्ठामि। अधुना शब्दार्थान् पश्यामः। मुच्यताम् इति अस्मिन् क्रियापदे मुच् इति धातुः, कर्मणि लोट् लकारः, प्रथमपुरुषः, एकवचनं च वर्तते। त्यजतु इत्यर्थः। गणिकायाः इत्यत्र गणिका इति आकारान्त स्त्रीलिङ्गशब्दः षष्ठी विभक्तिः, एकवचनम् अस्ति, अर्थात् वसन्तसेनायाः। अस्तु अर्थात् समीचीनम् अस्ति। जीवविनिमयम् इत्यत्र जीवविनिमय इति अकारान्तपुल्लिङ्गशब्दः
द्वितीया विभक्तिः एकवचनम् अस्ति। अर्थात् प्राणानां परिवर्तनं कृत्वा इति अस्मिन् पदे क्रि इति धातोः कृत्वा इति प्रत्ययः वर्तते, अर्थात् विधाय इत्यर्थः। स्वकार्यम् इत्यत्र स्वकार्य इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। निजकार्यम् इत्यर्थः। अनुतिष्ठामि इति अस्मिन् पदे अनु उपसर्गः स्था इति धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। करोमि अथवा सम्पादयामि इत्यर्थः। अधुना भावार्थम् अवगच्छामः। मुच्यताम् अर्थात् त्यक्तव्यम्। किं त्यक्तव्यम्? शरीरं त्यक्तव्यम्। कस्याः शरीरं त्यक्तव्यम्? अस्याः गणिकायाः शरीरं त्यक्तव्यम्। केन गणिकायाः शरीरं त्यक्तव्यम्? परिव्राजकेन गणिकायाः शरीरं त्यक्तव्यम्। वाक्ये भगवन् इति पदं कस्मै प्रयुक्तम्? वाक्ये भगवन् इति पदं परिव्राजकाय प्रयुक्तम्। भगवन् मुच्यतां गणिकायाः शरीरम् इति वाक्यं कः कं प्रति वदति? भगवन् मुच्यतां गणिकायाः शरीरम् इति वाक्यं यमपुरुषः परिव्राजकं प्रति वदति। अनुतिष्ठामि अर्थात् कार्यं सम्पादयामि। कः कार्यं सम्पादयति? यमपुरुषः कार्यं सम्पादयति। यमपुरुषः किं कार्यं सम्पादयति? यमपुरुषः स्वकार्यम् अनुतिष्ठति। यमपुरुषः किं कृत्वा स्वकार्यम् अनुतिष्ठति? यमपुरुषः जीवविनिमयं कृत्वा स्वकार्यम् अनुतिष्ठति। यमपुरुषः कस्याः जीवविनिमयं कृत्वा स्वकार्यम् अनुतिष्ठति? यमपुरुषः अस्याः गणिकायाः जीवविनिमयं कृत्वा स्वकार्यम् अनुतिष्ठति। परिव्राजकः गणिकायाः शरीरं त्यक्त्वा स्वशरीरे आगच्छति। यमपुरुषः गणिकायाः जीवविनिमयं कृत्वा गच्छति। तदा परिव्राजकः आशीर्वादवचनं वदति। शिवमस्तु सर्वजगतां परहितनिरता भवन्तु भूतगणाः दोषाः प्रयान्तु नाशं सर्वत्र सुखी भवतु लोकः। आदौ अस्य पद्यस्य पदच्छेदं कुर्मः। शिवम् अस्तु सर्वजगतां परहितनिरता भवन्तु भूतगणाः दोषाः प्रयान्तु नाशं सर्वत्र सुखी भवतु लोकः। अधुना अन्वयं पश्यामः। सर्वजगतां शिवम् अस्तु भूतगणाः परहितनिरताः भवन्तु दोषाः नाशं प्रयान्तु लोकः सर्वत्र सुखी भवतु। इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यन्तु। सर्वजगताम् इत्यत्र सर्वजगत् इति तकारान्त नपुंसकलिङ्गशब्दः षष्ठीविभक्तिः बहुवचनम्, अर्थात् सम्पूर्णसंसाराणाम्। शिवम् इत्यत्र शिव इति अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। कल्याणम् इत्यर्थः। अस्तु इत्यत्र अस् इति धातुः लोट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। भवतु इत्यर्थः। भूतगणाः इत्यत्र भूतगण इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् प्राणिगणाः
अथवा मानवाः इति। परहितनिरताः इत्यत्र परहितनिरत इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् अन्येषां हितं कुर्वन्तः। दोषाः इत्यत्र दोष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् अवगुणाः इत्यर्थः। नाशम् इत्यत्र नाश इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते। नाशनम् अथवा समापनम् इत्यर्थः। प्रयान्तु इति अस्मिन् क्रियापदे प्र उपसर्गः या इति धातुः लोट्लकारः प्रथमपुरुषः बहुवचनं च वर्तते। गच्छन्तु इत्यर्थः। लोकः इत्यत्र लोक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, संसारः इत्यर्थः। सुखी इत्यत्र सुखिन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रसन्नः इति। भवतु इत्यत्र भू इति धातुः लोट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् भवेत् इति। अधुना अस्य श्लोकस्य भावार्थम् अवगच्छामः। सम्पूर्णविश्वस्य कल्याणं भवेत्। संसारस्य सर्वे प्राणिनः परोपकारं कुर्वन्तु। अवगुणानां नाशः भवेत्। संसारः प्रसन्नः भवतु इति। इदानीं प्रश्नोत्तराणां माध्यमेन श्लोकस्य भावार्थम् अवगच्छामः। अस्तु अर्थात् भवेत्। किम् अस्तु? शिवम् अस्तु। शिवम् इति पदस्य कः अभिप्रायः? शिवम् अर्थात् कल्याणम् इति अभिप्रायः। केषां कल्याणं भवतु? सर्वजगताम् अर्थात् सम्पूर्णलोकानां कल्याणं भवतु। भवन्तु अर्थात् भवेयुः। के भवेयुः? भूतगणाः भवेयुः। भूतगणाः कीदृशाः भवन्तु? भूतगणाः परहितनिरताः भवन्तु। श्लोके परहितनिरताः इति पदस्य कः अभिप्रायः अस्ति? परहितनिरताः अर्थात् परोपकारे रताः इति अभिप्रायः वर्तते। दोषाणां किं भवेत्? दोषाणां नाशनं भवेत्। भवतु अर्थात् भवेत्। कः भवेत्? लोकः भवेत्। लोकः कीदृशः भवेत्? लोकः सुखी भवेत्। लोकः कुत्र सुखी भवेत्? लोकः सर्वत्र सुखी भवतु इति। मित्राणि, एतावता अस्माभिः भगवदज्जुकम् इति तृतीयपाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।